सुस्वागतम्। अभिनन्दनम्। भवतां ज्ञानपिपासां शमयितुं वार्तावली मन्दाकिनीं समादाय भवतां समीपे समागताः स्मः। भवतां स्नेहेन जिज्ञासाभिश्च वार्तावलीयं प्रतिदिनं पल्लविता पुष्पिता च। अहमस्मि ऋचा, मया सह विद्यते सञ्जयः। अद्यतन्यां वार्तावल्यां वयं ज्ञानभक्ति मनोरञ्जनानां त्रिवेणीं समादाय समुपस्थिताः स्मः। संस्कृति संस्कृतयोः त्रिवेणीयं काचित् गरीयसी प्रतिष्ठा अस्ति। सञ्जय, वाराणसी इत्यनयोः नद्योः सङ्गमस्थली वाराणसी वर्तते। अनया एव वाराणस्या पारे सहस्रं वर्षेभ्यः अस्माकं संस्कृतिः संस्कृतं च सुष्ठुतया सुरक्षिते। वाराणसी या हि बनारस नाम्नापि ज्ञायते। चलामः वाराणसीस्थ पाणिनीय कन्या गुरुकुलस्य छात्राभिः वयम् अद्यतनं सुभाषितं कर्णगोचरीकुर्मः। न नित्यं लभते दुःखं, न नित्यं लभते सुखं, सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखम्। न नित्यं लभते दुःखं, न नित्यं लभते सुखं, सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखम्। जिस तरह सदा सुख नहीं मिलता, उसी तरह दुख भी सदैव नहीं रहता। सुख के उपरांत अगर दुख मिलता है तो दुख के बाद सुख भी मिलेगा। Not everlasting is either pain or pleasure. Pleasure follows pain and pain follows pleasure. सत्यं जीवनं नाम सुख दुःखमयम्। गीतायामपि भगवता उक्तमस्ति, दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतराग भयक्रोधः स्थितधीर्मुनिरुच्यते। सुरभारती कविताहासेन महाकवि भासेनापि स्वप्नवासवदत्ते निगदितं चक्रार पंक्तिरिव गच्छति भाग्यपंक्तिः। सम्प्रति अस्मिन्नेव चक्रे प्रवाहि वार्तायाम् अग्रेसरामः दैशिक वैदेशिक वार्ताः प्रति। प्रधानमन्त्रिणा नरेन्द्रमोदिना आन्ध्रप्रदेशस्य नूतनराजधान्याः अमरावत्याः आधारशिला स्थापिता। प्रवर्तमानशताब्दस्य 24 वर्षं यावत् इयं भारतस्य आधुनिकतमा नगरी भविष्यति। जनतां सम्बोधयन्नसौ आह यदमरावती जनानां राजधानी। राष्ट्रपतिना प्रणबमुखर्जिना देशे प्रवर्धमानायाम् असहिष्णुतायां चिन्ता प्रकाशिता। पश्चिमबङ्गालस्य बीरभूमे कस्मिंश्चित् कार्यक्रमे असौ अभाणीत् यद् विविधता भरितया भारतीयसभ्यतया नैकाः विचारधाराः अङ्गीकृताः, अस्माकं संविधाने अपि इदम् अनुमतम्। प्रशासनेन द्विदलानाम् अवैधसञ्चयं विरुध्य कठोरं विधानमाचर्यते। 5 राज्येषु सहसान्वीक्षणेन बृहन्मात्रायां सञ्चितं द्विदलदलमधिगृहीतम्। वित्तमन्त्री राष्ट्रियन्यायिकनियुक्त्यायोगविषये प्राभाषत यदुच्चतमन्यायालयस्य निर्णयेन भारतस्य संवैधानिकसंरचना उपेक्षिता। तेन प्रोक्तं यन्यायपालिकायाः स्वातन्त्र्यसंरक्षणेन समं ससंसदीयलोकतन्त्रं संविधानस्य अन्येषु अपि पक्षेषु अवधानं देयम्। राष्ट्रपतिः प्रणबमुखर्जी प्रवर्तमानशताब्दस्य 14 वर्षीयान् सङ्गीतनाटकाकादमी वृत्तिः, सङ्गीतनाटकाकादमी पुरस्कारांश्च समार्पयत्। सम्मानोऽयं ललितकलाक्षेत्रे विशिष्टकार्याणां कृते प्रदीयते। राष्ट्रियस्वयंसेवकसङ्घप्रमुखेण मोहनभागवतेन प्रोक्तं यत् देशे सम्प्रति आशावादात्मविश्वासयोः परिवेशो दृश्यते। भारतेन विश्वस्य सकलैरपि देशैः साकं मैत्रीसम्बन्धाः दृढीकृताः। आध्यात्मिकगुरुः श्री एम प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अमेलीत्। प्रधानमन्त्रिणा श्री एम द्वारा प्रदत्ताः प्रेमशान्तिसौहार्दसन्देशाः प्रशंसिताः। श्रीमोदिना ट्विटर माध्यमेन कथितं यत् श्री एम आध्यात्मिकशक्तिपुञ्जः गीताकुरानयोश्च पारङ्गतः। संयुक्तराष्ट्रसङ्घेन अन्ताराष्ट्रियव्यवसायं सरलीकर्तुं भारतस्य भूमिका प्रशंसिता। 19 देशेषु विहिते सर्वेक्षणे भारतं दक्षिणैशियायां सर्वाग्रगामी। क्रिकेट क्रीडकेन वीरेन्द्र सहवागेन अन्ताराष्ट्रिय क्रिकेटतः संन्यासस्य घोषणा कृता। अनया सह सहवागेन इंडियन प्रीमियर लीगतः अपि संन्यासोऽङ्गीकृतः।
पारंपरिक हर्षोल्लासेन सह अशेषेऽपि देशे दुर्गापूजा दशहरा पर्वणि च समायोज्येताम्। असत्ये सत्यस्य जयरूपेण रावणस्य पुत्तलिकानां दहनं कृतम्। अस्माकं देशस्य महात्मना गौतमबुद्धेन सहनशीलतया तपसा च जीवनयापनस्य अष्टाङ्गमार्गपद्धतिः प्रदर्शिता, तथा च तस्य अनुयायिनः सम्पूर्णेऽपि विश्वे व्याप्ताः सन्ति। तर्हि मिलामः तस्य अनुयायिषु अन्यतमेन एस्टोनिया देशस्य बौद्धदर्शनविषयस्य विदुषा प्रोफेसर् मर्त् लेमिनेट्स् महोदयेन सह। Today we have with us Senior Researcher in Chinese Studies, Center for Oriental Studies, University of Tartu, Estonia, the President of Estonian Oriental Society, Mr. Mert Leminets. I welcome you, sir, on behalf of TD News. Namaste. Sir, you are familiar with both Estonian and Indian culture. What do you teach in Indian studies? In Indian studies at my university, I am teaching mainly the primary course of Sanskrit and sometimes some courses in Indian culture and history. I like most teaching Sanskrit because the Sanskrit sometimes it is called Sanskrit is the language of languages. It's a very ancient and very perfect language. Is all the potentiality which one language contains there is present in Sanskrit. You are quite aware of Sanskrit literature. Among the branches of Sanskrit studies, what do you like the most? Because already quite long period, maybe some 30 years, the focus of my research and also the practice, I can say, is Buddhism. Mainly the Mahayana Buddhism, and therefore I think among the very rich Sanskrit language literature, I may say that I know best the Sanskrit Mahayana literature, especially the Mahayana Sutras. Mahayana Sutras that are composed some 2000 years ago. And for me, the Mahayana Sutras are very philosophical. They contain the, I can say, all the wisdom of the mankind, because I have studied the Western philosophy also, and I have never seen so deep and so in the literature terms so beautiful expression of the wisdom as in many Mahayana sutras. As you mentioned, you love Buddhism. Tell us those gospels of Buddhism which attracts you most. Core of the Buddhist doctrine or Buddhist teaching is very simple. The fundaments of Buddhist teaching is so-called Four Noble Truths. And what are the Noble Truths? Buddha said, first truth, life is suffering. Our life is full of suffering. The second truth is the suffering has cause. The third is you can release from suffering. And the fourth is the very exact so-called noble eightfold path, what you have to follow to release from the suffering. Two things are very often stressed. This is the wisdom and compassion. As Buddhists say that the wisdom and compassion are like the two wings of the bird. If bird has only one wing, it cannot fly. It fall down and hurt itself. If there is only another wing, the same. And the human being also, if one is one-sidedly wise, has a lot of knowledge but not compassion, he is not complete person. He is only compassionate, very maybe sensitive,
then again it's like only one wing. But both must be developed, and therefore the Buddhist doctrines always are teaching how to develop the both. So do you really think that Sanskrit studies are necessary to know India in a better way? Absolutely, because in order to know and understand the contemporary India, you surely must know the history of India, because India has many thousand years of unbroken history and many contemporary items in Indian society. You cannot understand it in deep if you don't know the history. And if you want to learn Indian history, Indian cultural history, you cannot learn it in a good way if you don't know at least a little bit Sanskrit. Is there any type of similarity between Estonian and Indian culture? Yeah, this is a very good question. If I think about, then the first answer maybe was no, but I know this is not truth. Of course, Estonia is very tiny nation, and actually we have developed in quite separate ways in India and Estonia, and historically we maybe have not very much common. What I can remember very quickly, at least two words. The number 100 in Estonian language is sada, like in Sanskrit shata. It must be very, very ancient loan word from, of course, not directly from Sanskrit, but from some Proto-Indo-European. And another word is the word taevas, which must be, taevas means the heavens, or sometimes for the god, also we call taevas. God is living in the taevas, and there are synonyms. And the taevas must be, the linguists say that it's related to the Sanskrit word deva, taeva, which means God. So, as conclusion, we can see that Estonia and Estonian culture and Indian culture are going more and more through yoga and through spirituality, are going more and more closer. And through this yoga culture and meditation culture, again, we can understand India better. Thank you so much, sir, as you came in our show. Thank you for watching me. अपदीपो भव सत्यम अस्मिन् क्षणभंगुरे संसारे सर्वदुःखानां निवारणाय ज्ञानम् एव एकः मार्गः विद्यते ऋते ज्ञानान् न मुक्तिः। सत्यं ज्ञानस्य अधिगमनेन एव दस्युः अपि वाल्मीकिः ऋषित्वं कवित्वं च याति। चलामस्तावत् संस्कृतशिक्षणं प्रति, यत्र लघु लघु वाक्यैः वाल्मीकि जीवनदर्शनं प्रदर्श्यते। नमस्कार। 27 अक्टूबर को हम सभी महर्षि वाल्मीकि की जयंती मना रहे हैं। उनकी जयंती के इस अवसर पर उनके जीवन के बारे में हम कुछ बातें करते हैं। आइए जानते हैं। महर्षि वाल्मीकि संस्कृत साहित्यस्य आदि कविः मन्यते। महर्षि वाल्मीकि संस्कृत साहित्यस्य आदि कविः मन्यते। महर्षि वाल्मीकि संस्कृत साहित्यस्य आदि कविः मन्यते। आदि कवि अर्थात वो संस्कृत साहित्य के पहले कवि थे। अस्य कृतिः रामायणं संस्कृत साहित्यस्य आदि काव्यं स्वीक्रियते। अस्य कृतिः रामायणं संस्कृत साहित्यस्य आदि काव्यं स्वीक्रियते। अस्य कृतिः रामायणं संस्कृत साहित्यस्य आदि काव्यं स्वीक्रियते। इनके द्वारा लिखी गई रामायण संस्कृत साहित्य का सबसे पहला काव्य ग्रंथ माना जाता है। कवि वाल्मीकिः पूर्वम् एकः दस्युः आसीत् इति कथ्यते।
कवि वाल्मीकिः पूर्वम् एकः दस्युः आसीत् इति कथ्यते। कवि वाल्मीकिः पूर्वम् एकः दस्युः आसीत् इति कथ्यते। आश्विन पूर्णिमायाम् एव अस्य जयन्ती अभिमन्यते। आश्विन पूर्णिमायाम् एव अस्य जयन्ती अभिमन्यते। आश्विन पूर्णिमायाम् एव अस्य जयन्ती अभिमन्यते। आश्विन पूर्णिमायाम् एव अस्य जयंती अभिमन्यते। अभिमन्यते अर्थात मनाई जाती है। तो ये थे आज के हमारे वाक्य। संस्कृत सीखने के लिए आप सब देखते रहिए वार्तावली। अगले सप्ताह फिर मिलेंगे, तब तक के लिए नमस्कार, शुभमस्तु। सत्यम एकस्य दस्योः हृदये क्रौञ्च वियोगजः पीडा शोकः करुणा श्लोकत्वम् आगतः निश्चप्रचमेव एतद् अंतर्ज्ञानेनैव संभवति। आदिकवि वाल्मीकि विरचितं रामायणं संस्कृत साहित्ये अद्भुतं काव्यं वर्तते। काव्यस्य चित्रबन्ध काव्यविधां पश्यामस्तावत् शब्दक्रीडा माध्यमेन। संस्कृत साहित्ये शब्दाधारिता क्रीडा यत्र तत्र दरीदृश्यते। कालिदासः, भर्तृहरिः, भारविः, माघः, श्रीहर्षः इत्यादयः बहवः स्वनामधन्याः कवयः स्वप्रमुखरचनासु सरलतया क्वचित् शब्दक्रीडारूपेण चित्रकाव्यं प्रस्तुतवन्तः। यद्यपि जटिलव्याकरणात्मकसंरचनायुक्ताः इमाः रचनाः प्रायशः दुर्बोध्याः भवन्ति, तथापि भाषादृष्ट्या शब्दप्रयोगदृष्ट्या च एतासु रचनासु अप्रतिमं सौन्दर्याधानं भवति। आगच्छन्तु एवंभूतं मौलिकं संस्कृतभाषायाः असीमसम्भावना प्रदर्शकं च पद्यमेकं तावत् आस्वादयामः। काङ्क्षन् पुलोमतनयास्तनपीडितानि वक्षस्थलोत्थितरयाञ्चनपीडितानि पायादपायभयतो नमुचिप्रहारी मायामपास्य भवतोऽम्बुमुचां प्रसारी। इस श्लोक के अक्षरों से ज्यामितीय आकृति बनती है, जैसे कि पहले और दूसरे पद का हर दूसरा अक्षर और तीसरे और चौथे पद का भी हर दूसरा अक्षर एक जैसे हैं। इस आकृति के प्रारूप को गौमूत्रिका भी कहते हैं, क्योंकि ये विचरण करती हुई गाय के गौमूत्र से निर्मित आकृति के समान है। ये श्लोक चित्रबंध काव्य कहलाते हैं। जो अस्त्र के रूप में वज्र का प्रयोग करते हैं, जो आसमान में मेघों को तितर बितर करते हैं, जो दैत्य पुलोम की पुत्री शची के साहचर्य के आनंद की इच्छा रखते हैं, वो इंद्र आपकी समस्त विपत्तियों व दुर्भाग्य से रक्षा करें। May Indra, who uses the thunderbolt as his weapon, who disperses the clouds in the sky, who desires to enjoy the pleasures of his consort Sachi, the daughter of the demon Puloma, may that Indra, having removed all illusions, protect you from the fear of all dangers and misfortunes. संस्कृत साहित्यम् एतादृशैः नैकैः उत्कृष्टकाव्यदीपैः दैदीप्यमानं राजते। एहि दीपे ज्वलिते एहि सूर्ये शमिते। संजय, किं भवान् अपि स्पर्धा गीतानुवादार्थं प्रवृत्तः? आम्, न केवलम् अहम्, अपि तु देश विदेशतः दर्शकाः अस्मभ्यं स्पर्धा गीतानुवादान् प्रेषयन्तः सन्ति। अति लघुवयसि एव संगीतयात्रायाः प्रारम्भं कुर्वाणः गीतसङ्गीतकारः रवीन्द्र जैनः, येन खलु सौदागर, गीतगाताचल, पहेली प्रभृतिषु चलच्चित्रेषु सङ्गीतनिर्देशनं कृतम्।
संगीतक्षेत्रे तस्य योगदानं स्मरन्तः स्मारयन्तश्च वयं पुनः प्रस्तुमः स्पर्धागीताय चितचोर चलच्चित्रस्य गीतमिदं जब दीप जले आना। जब दीप जले आना, जब शाम ढले आना, जब दीप जले आना, जब शाम ढले आना, संकेत मिलन का भूल न जाना, मेरा प्यार न बिसराना, जब दीप जले आना। गीतस्य गेयतानुकूल विशुद्ध मौलिकानुवाद प्रेषणाय अन्तिमावधिर्वर्तते अस्य मासस्य 28तमो दिनाङ्कः। विजेतुर्नामोद्घोषणं 31तमे दिनाङ्के वार्तावली कार्यक्रमे घोषयिष्यते। एतदर्थम् अस्मदीयान्तर्जालीय सङ्केतावलिः विद्यते ddnews4sanskrit@gmail.com। ट्विटर माध्यमीयम् अस्मदीय नूतन सम्पर्कं सोत्साहम् उपयुज्यते इति तु नूनं हर्षविषयोऽस्ति। अस्मिन् सप्ताहेऽपि अस्माभिः प्राप्तानि भवतां प्रतिस्पन्दनानि। अमर्रोत् ब्रूते यत् अहं नियमितरूपेण वार्तावलीं पश्यामि। अत्युत्तमः कार्यक्रमः एषः। डीडी न्यूज़ वाहिनी बहुभिः धन्यवादैः सभाज्यते। सुदीप्त नन्दी महाभागेन निगदितम् अयं वार्तावली कार्यक्रमः संस्कृतानुरागिणां कृते अत्युत्तमः प्रेरणाप्रदश्च। आगामिन्यां जब दीप जले आना इति संस्कृतगीतानुवाद स्पर्धायाम् अहं सोत्साहं भागं ग्रहीष्यामि। हरिदत्त वशिष्ठ महाभागेन प्रोक्तं वार्तावल्याः अहं नियमितदर्शकोऽस्मि। कार्यक्रमोऽयं प्रतिदिनं लोकप्रियतां याति। भवद्भिः डीडी न्यूज़ इत्यस्य राष्ट्रियदृश्यश्रव्यप्रसारणवाहिनीत्वं सिद्धम्। परमेशकुमार महोदयेनोक्तं भवतां वार्तावली कार्यक्रमः भारतीयसंस्कृतेः गौरवस्य च स्मारकः वर्तते। ये केऽपि अमुं पश्यन्ति अवश्यं ते प्रेरिताः भवन्ति। गीतानुवादः तु अद्भुतः आसीत्। दशहरा दुर्गापूजयोः पावनेऽस्मिन् काले देव्याः शक्त्याः महिषासुरमर्दिनी स्वरूपं पश्यामः, यत्र साक्षात् नवदुर्गाः कन्यारूपेण स्वस्वरूपं वर्णयन्ति। गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्ध्यशिरोदिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकवर्दिनि शैलसुते।
वन्दे गुरुपरम्पराम् इति नाम्ना शोभते अयं दैविक संगीत उत्सवः। अयं गानस्तोत्रविषयः भाविकाल शिशूनाम् एवं मनुष्याणां सर्वेषां कृते महत् उपकाराय भवेत्। अस्मिन् वन्दे गुरुपरम्परां नाम गानविषये नव कन्यकागणैः अतिरमणीयतया महिषासुरमर्दिनी स्तोत्रं सुष्ठु गीतं भवति। भक्ति भावना प्लावितया अनया प्रस्तुत्या विरम्यते अद्यतनी वार्तावली। आगामी सप्ताहे अस्मिन्नेव दिने अस्मिन्नेव समये पुनर्मिलामः। भवेत् तावत् शुभं मंगलम। नमस्कारः। गिरिवरविन्द्य शिरोधिनि